श्री गणेशाय नमः। नमः शिवाय। सोमेश्वराय नमः। वन्दे शशाङ्कशेखरं शम्भुं करुणासागरमीश्वरम् भक्तवत्सलमाद्यं देवं सोमेशं प्रणमाम्यहम्। चन्द्रकलाधरं देवं त्रिनेत्रं नीलकण्ठकं शिवं शान्तिप्रदातारं भजेऽहं भक्तवत्सलम्। जय सोमेश्वर देवे विश्वनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। त्वमेव ज्ञानरूपश्च त्वमेवानन्दसागरः। त्वया धृतं जगत्सर्वं त्वमेव परमार्थदः। शशिधर महेशान गंगाधर दयानिधे भवान् मे हरि नित्यं स्यात् भक्तिरस्तु दृढा सदा। करुणाधार शम्भोतं सर्वदुःखविनाशक अज्ञानतमसो हन्ता भवरोगभिषग्वर। अमृतधारया नित्यं सिञ्च मां शशिशेखर। मनःशुद्धिं शरीरारोग्यं दीयतां मे महेश्वर। शीतला शुप्रभादेव सर्वसन्तापनाशक। भक्तचित्ते वसन्नित्यं आनन्दं वितनोषि। भट्पादाम्बुजसेवायां जीवनं सफलं मम। भवबन्धविमुक्तिश्च भवेद्जीवनदर्शनात्। पूर्वे मां पातु सोमेशः दक्षिणे नीललोहितः। पश्चिमे विश्वनाथश्च उत्तरे चन्द्रशेखरः। भद्रे रक्षतु कैलासी अधस्तात् पशुपतिः प्रभुः। सर्वतो मा सदा पातु महादेवो दयानिधि। गृहे पातु गिरीशो मार्गे पातु वृषध्वजः। स्वप्ने जागरणे चैव शिवनाम सदा मम। यस्य स्वनरमात्रेण दुःखशोको विनश्यतः तं सोमेशं नमस्यामि भक्तानुग्रहकारकम्। आरोग्यं धनसम्पत्तिं विद्यां कीर्तिं च देहि मे। सन्ततिं सौख्यमैश्वर्यं शिवभक्तिं परां तथा। त्वमेव माता च पिता त्वमेव सुहृदव्ययः। त्वमेव जीवनाधार त्वमेव परमेश्वरः। तदुक्तस्तोत्रपाठेन भक्तिर्जायेत शङ्कं। कुरेव मे महत्पुण्यं तदेव मम जीवनम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।
शशिधरं शिवं वन्दे सौम्यरूपं सनातनं यस्य दृष्ट्या क्षणेनैव शाम्यन्ति सकला व्यथा सोमबिम्बसम्प्रख्यं करुणापूर्णलोचनं भक्तहृत्पद्मनिलयं वन्दे देवम् उमापतिम् कलाधरं कृपासिन्धुं शान्तिदं शङ्करं विभुमं हृदि मे नित्यवासं तवं कुरु देव दयानिधे यत्र नाम तवोच्चारः तत्प्रसिद्धिर्न संशयः यत्र भक्तिर्भवेत् शम्भो तत्र लक्ष्मीस्थिरा भवेत् न मे राज्यं न मे भोगः न मे स्वर्गस्य कामना भक्तिमेकां हृदेहि ते सोमेश करुणानिधे त्वमेव मे गुरुर्नित्यं त्वमेव परमं तपः त्वमेव हृदये दीपः त्वमेव परमं हम करुणामृतवर्षेण सिञ्च मां शशिशेखर अन्तःकरणशुद्धिं च ज्ञानदीपं प्रचोदय भवसागरमं नाना त्वमेव परमेश्वर त्वन्नामस्तरणे हैवे कारयस्व कृपानिधे हृदे बन्धवन्नित्यं पुरे देवं परं धरे पौरीषु विजयः सर्वः त्वत्प्रशन्न महेश्वर रोवाडूरं त्वनायन्तो दैरित्यं यस्य तुक्षिरधुम् दुःखछायारिणश्येत् शिवभृत्या निरन्तरे वलन्मातु जया सिन्धु ऋद्धां पातु ऋषध्वजः युवादः पातु ऋष्वशाः सर्वान् पातु सदाशिवः यः पठच्छठया नित्यं सोमेशस्य ज उत्तरं तस्य चित्ते वसेच्छं सर्वमङ्गलदाय तद् निथमायं सुखं नित्या तीर्थैर्भरं च वाधत्